ॐ गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्यं स्मायुः कामार्थसिद्धये। प्रथमनं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादश चैतानि नामानि श्रीसञ्जयः पठेन्नरः न च विघ्नभयं तच्च सर्वसिद्धिकरं प्रभो। विद्यार्थिं लभते विद्यां धनार्थिं लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेन्द्रं पतिस्तोत्रं षड्विंशतिः फलं लभेत्।